अथ कल्याणवृष्टिस्तवः। कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मीस्वयंवरणमङ्गलदीपिकाभिः सेवाभिरम्भ तव पादसरोजमूले नाकारि किं मनसि भाग्यवतां जनानाम्। एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य। ईशत्वनाम कलुषा कति वा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति। लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पकोटिसुभगास्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः। हन्तुः पुरामदिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्थं देहस्य शश्वदमृता प्लुतशीतलस्य। सर्वज्ञतां सरसि वाक्पटुतां प्रसूते देवी त्वदङ्घ्रिसरसीरुहयो प्रणामः। किञ्च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाचि। कल्पद्रुमैरभिमत प्रतिपादनेषु कारुण्यवारिधिविरम्भ भगवत्कटाक्षैः आलोकयत् त्रिपुरसुन्दरीमामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम्। हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदेवतेषु। त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव। लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत् त्रिपुरसुन्दरीमां कदाचित्। नूनं मया तु सदृश करुणैकपात्रं जातो जनिष्यति जनो न च जायतेव। ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्यां किं नाम दुर्लभमिह त्रिपुराधिवासे। मालाकिरीटमदवारणमाननीय तां सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी
त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यत्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य कण्डपरशो परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्थं तेजः परं बहुलकुङ्कुमपङ्कशोणं भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणनिलयं परमामृतार्थम्। ह्रीङ्कारमेव तव नाम तदेव रूपं त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति। त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति नरसेरुहसम्भवादे। ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवे तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीः शिरस्थायिने। वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घम्बयः। वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घम्बयः। इति श्रीमत्परमहंस परिव्रजकाचार्यस्य श्रीगोविन्दभगवत्पूज्य पादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ कल्याणवृष्टिस्तवः।